ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः वरवरदसर्वजनमेव शमो नय स्वाह ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः शिवशज्ञैतरुपिण्य ॐ नमः शिवाय ॐ ॐ ॐ श्रीगुरुभ्यो नमः मुगिलचल्लवेणुगोपालदत्तात्रेय स्वामिने नमः ॐ शां जं मैं वों रं दुं क्रं क्रं ॐ नमः शिवाय वेणुदत्तात्रेय नमो ॐ मैं द्रौ ग्रूं श्रीं वेणुदत्तलक्ष्मीदेव्यै नमः ॐ ह्रीं रौं ह्रीं रौं विष्णुशक्तयेन कमलाल श्रीमेरुचक्रमा नमः ॐ श्रीमात्रे नमः ॐ श्रीगुरुभ्यो नमः गुरु ब्रह्मा गुरु विष्णु गुरु देवो महेश्वर गुरु साक्षात पर ब्रह्म तस्म श्री गुरव नम गुरु पादुकाष्टक श्री समित जगम परम प्रकाशम गोचर वेदवर्जित प्रमेयमोजित कलम निर्मलं निगमन्तमद्भुतमप्यसमनोत्तमं प्रातरे वहि मानसे गुरुपादुकाद्वयमाश्रये नादबिन्दुकलात्मकं दशनादवेदविनोदितं मन्त्रराजपराजितं निजमण्डलान्तरभाषितम् पञ्चवर्णमखण्डमद्भुतमादिकारणमच्युतं प्रातरे मानजे गुरुपादुकाद्वयमाश्रये हन्तचारुमखण्डनादमनेकवर्णमरूपकं शब्दजालमयं चराचर चक्रराजमनागतोद्भवमेघवर्णमतत्परं प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये बुद्धिरूपमबद्धकम् त्रिदैवकूटस्थनिवासिनं निश्चयं निरतप्रकाशमनेकसदृचिरूपकम्

प्रातरे वहि मानसे गुरुपादुकाद्वयमाश्रये पञ्चमोद्र सुलक्ष्य दर्शनभावमात्रनिरूपणं विद्युदादिदगद्दगित दगद, विनोदकान्तिविवर्तनंत्रयवर्तिणं सदसद्विवेकमयमायिकम् प्रातरे वहि मानसे गुरुपादुकाद्वयमाश्रये पञ्चवर्णसुखं समस्तरुचेर्विचित्रविचारिणं चन्द्रसूर्यचिदाग्निमण्डलमण्डितं घनचिन्मयं चित्कला परिपूर्णमण्डलचित्समाधिनिरीक्षितं प्रातरे वहि मानसे गुरुपादुकाद्वयमाश्रये तैज प्रपप्रपाज्ञ चेतसा चेतसमन्तरात्मनिज स्थितं सर्वकारणमीश्वरं निटलान्तरालविहारिणं प्रातरे महि मानजे गुरुपादुकाद्वयमाश्रये सप्त कञ्चन दीप्यमानमहानुरूपमरूपकं चन्द्रकन्धरतारकैरवमुज्ज्वलं परमं पदं नीलनीरदमजमस्तिता विद्युदाभाविभाषितं प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये इति पादुकाष्टकं सम्पूर्णम् श्री गुश्रीगुपादुका होंगुपादुकाहात्म्य स्त्रोत्र मज्ज्युवाच कुलेा पादुका भक्तिलक्षण आचारमें देंश मे कुणा निधे ईश्वर उच शृणु दी प्रवच्यामी यम परप्च्छ तय श्रवणमात्रे नक्तिरासु प्रजाते वाग्भवामूलवलये सूत्राद्या कबलीकृताः एवं कुलार्णवे ज्ञानं पादुकायां प्रतिष्ठितं कोटिकोटिमहादानात् कोटिकोटिमहाव्रतात् कोटिकोटिमहायज्ञात् परा श्रीपादुका स्मृतिः कोटिकोटिमन्त्रजपाजपा जपा जपा जपात् जपा, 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 कोटितेवगाहनात् कॉटिदेवाचना देवी परा श्री पदुका कृति महारोजे मोहोत्पाते महादोषे महाभये महापरी महापापे मृता रक्षति पादुका दुराचारे दुरालापे दुस्संगे दुष्पतिग्रहे दुर्बुद्धौ मृतौ मृतौति पादुका

न हि शास्त्रात् परं ज्ञानं न पुण्यं कुलपूजनात् ध्यानमूलं ज्ञानमूलं पूजामूलं गुरोः परं मन्त्रमूलं गुरोर्वाक्यं गुरोः कृपा गुरुमूला क्रिया सर्वालोचेऽस्मिन् कुलनायिके तस्मां सित्यर्दं बद्धिसंयुतैः इति कुलार्णवतन्त्रे द्वादशोल्लासे ईश्वरपार्वतीसंवादे श्रीगुरुपादुकामाहात्म्यस्तोत्रं सम्पूर्णम् ॐ श्रीगुरुभ्यो नमः श्रीतोष्टकम् ॐ श्रीतोटकाष्टकम्

रचयाखिलदर्शनतत्त्वविदं भवशङ्करजेधिकमे शरणो भवता जनता सुहिता भविता निज बोधविचारणचारुमते कलयेष्वरगीवविवेकविदं भवशङ्करजेधिकमे शरणम् भवये व भवानी तिमे नितराम समजायत चेतसी कहुति किता मम वारय मोह महाजलजिं भवसंकर जेजि कमे जरनौ सुकृते हिकृते सुकृते हिकृते बहुदा भवतो भविता समदर्शन लालससा अतिदीनमिमं परिपालय मां भवशङ्करजे जिगमे शरणं जगति मवितुं कलिता कृतयो विचरन्ति महामः सच्छलता सच्छलतः अहिमां सुरेवात्रविभाषि गुरो भवशङ्करजे वरोपहुंगव पुंगव केतन ते धमतामयताम नहि कोपि सुधि शरणगत वत्सल तत्व निजे भव शंकर देषिकमे विदिता विदित नमय विद दैक न कनक किंचन कंचनमस्ति गुरु कृपां सेशिके शरणम् इतिगुरुपादुकास्तोत्रं संस्तोत्रावलिस्तं पूर्णं लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु ॐ शान्तिः अस्ति గురు పాదుకావళిని వింటూ ఉన్నట్టయితే స్తోత్ర స్తోత్ర స్తోత్రావళిని వింటూ ఉన్నట్టయితే సాయురారోగ్య ఐశ్వర్యాభివృద్ధి కలుగుతుంది గురువు అనుగ్రహం కలుగుతుంది శుభం భూ